ब्रो। ॐ श्री गणेशाय नमः। हरिः ॐ। ॐ प्रायस मे, प्रायस मे, प्रतिदिश मे, दिश मे, सग्रेतमं श्लोकं सदा दिश मे, जगनेन जग्याकल्पतं गानस मे, ध्यानस मे, समनस मे, त्रिगन्धास मे, चतुष मे, श्रोतास मे, सगनेन जग्याकल्पतं ओजस मे, सहस्रात्मा समे, तनु समे, मधुमानि समे, संगेरी समे, सगनेन जग्यां सम्मा। ॐ ग्रेसा सम आधे पञ्च सम भोगाय स सम प्रजत्वाय स सम सुहिता सम समेह रोज संग्रेह संग्रेह सगनेन जग्याकल्पतं सतं समे श्रद्धा समे धन समे धन समे पृथत्वा समे कृत समे मोद समे धात समे श्रणीसा समे वितन्ता समे सगनेन जग्याकल्पतं ऋतं समे वृतं समे यश समे जीवत्वा समे दृगातो समे धृतत्वा समे रोहत्वा समे दुष समे सगनेन जग्याकल्पतं जाता समे धता समे धृत समे विष समे सहस्रा समे घोषत्वा समे ज्ञान समे सुष समे सुतेत समे सगनेन जग्याकल्पतं अकुला समे सकरन्दा समे सकृतावत् अग्नि सम इन्द्र समे सोमरथ सम इन्द्र समे सुकन्ते सम इन्द्र समे जगनेन जग्याकल्पतं मित समे भैदा समे भूत समे पति समे सुख समे प्रीधस्ता समे ऋतन्ता समे ऋधि समे मृत समे पति समे जगनेन जग्याकल्पतं बृहत्समे पति सम सोम समा तिलका समे आधीता समे प्रियात्वा समे मृदनादि समे सिद्धता समे मोधुरस्स समे सुरता समे जगनेन जग्याकल्पतं अस समे मृत्तिका समे गिरिता समे मृत्तिका समे त्रिका समे वनस्पता समे रिहरण्याः पञ्चक्षराज समे सत समे जगनेन जग्याकल्पतं अग्ने सम आपत् समे विरुता सम ओषध समे कृपता समे उदता समे सोमत्वा समे उदत्वा समे पञ्चाली पुज समे भूतं समे भूत समे जगनेन जग्याकल्पतं मधु समे मधुतता समे सर्वाणि समे धर्माणि समे सिकन्ता समे जगनेन जग्याकल्पतं अग्नि समे इन्द्र समे सोम समे इन्द्र समे अग्नि सो सरस्वती समे इन्द्र समे बृहस्पता समे इन्द्र समे जगनेन जग्याकल्पतं इन्द्रस्य इन्द्र समे वरुणस्य इन्द्र समे इन्द्रस्य गाना समे इन्द्रस्य स्वाहा समे इन्द्रस्य मरुता समे इन्द्रस्य भूस्वाहा समे इन्द्रस्य जगनेन जग्याकल्पतं समे इन्द्र सप्तम इन्द्र स्वायत ओषधि समे इन्द्रो प्राणस्य समे निसन्ता समे इन्द्रे प्रदिता समे जगनेन जग्याकल्पतं आगुं सुनतुः पृथिव्यक्वावसयतं दाव्यस्वाद्रिमाता भूता उरनन्त्याः देवं मैत्रेः वरुण स्वासमे प्रथमा शूद्रं समे जगनेन जग्याकल्पतम् आग्रायः प्रन्ता देवता वसयत सुत समे सतत्वा सर्वनरसा सम अग्निका समे इन्द्रं वरुणा तदम विशेषा सम तमे समा सम जगनेन जग्याकल्पतम् श्रोतमे श्रोतत्वा समे विदतमे विदता समे प्राणत्वा समे विदता समे सुता समे एकराधे समे सत्त्वाता समे एकराकन्त समे जगनेन जग्याकल्पतम् अग्ने सम धर्त समे प्राण सम प्राण समे वेद सत पृथिवी सम पृथिवी सम औषधि समे असकृता समे अग्नि सा समे जगनेन जग्याकल्पतम् तततम एकावचत एकादशतम एकादशतम त्रयोदशतम त्रयोदशतम एकाधिपुंशततम अप्तत्वागसयत एकाधिपुंशततमे त्रयोभिपुंशततमे।